ఓం శ్రీ సూర్యదేవాయ సూర్యదేవాయన అనారోగ్యంతో ఉన్నవారు ఈ స్తోత్రాన్ని నిత్యం భక్తి శ్రద్ధలతో పఠించడం వల్ల ఆరోగ్యం కుదుటపడుతుంది ఎల్లప్పుడూ రక్షణ కవచంలో ఉండే సూర్య కవచమిది శ్రీ సూర్య సాంబ సాంబ మహాభాహో మంగళం నామ कवचम् परमाद्भुतम् यज्ज्ञात्वा मन्त्रवित् सम्यक् फलम् प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद्विष्टुः सर्वेषाम् पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यामवाप्नुयुः कवचस्या ऋषिर्ब्रह्मा चन्दोऽनुष्टो बुदाहृतः श्रीसूर्यो देवता चात्रा नमस्कृतः। यशारोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु गृणीर्मे पातु बालकम् सूर्यो वा नायनद्वन्द््या आदित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टाफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयम् भुवनेश्वरी चन्द्रबिम्बं विंशधाद्यम् पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षिबिन्दुभूषितः एक एकाक्षरो महामन्त्रः श्रीसूर्यस्याप्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वांशाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तम् सदा पातु मनुत्तमः इति ते कथितम् दिव्यम् त्रिषु लोकेषु दुर्लभम् श्रीप्रदम् कान्तिधम् नित्यम् धनारोग्याभिवर्धनम् कुष्ठाधिरोगशमनम् महाव्याधिविनाशनम् त्रिसन्ध्यम् यः पटे नित्यम् आरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत्सर्वं भवेतस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसविताला न द्रष्टुमपि तां क्षमाः दुरादेवापलायन्ते तस्य सङ्कीर्तनादपि बोजपत्रे समालिक्या रोचना गुरुकुङ्कुमहे रविवारे च सङ्क्रान्त्या सप्ताम्यां धारयेत् धारयेत्साधकः श्रेष्ठः स परो मे प्रियो भवेत् त्रिलोहमद्यगम् कृत्वा धारये दक्षिणे करे शिखायामधवा खण्टे सोऽपि सूर्यो न संशयः इति ते कथितं साम्बा त्रैलोक्या मङ्गलाभिधम् कवचं लोके तव स्नेहप्रकाशितम् आज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्नाजायते तस्य कल्पकोटीशतैरपि इति త్రైలోక్యమంగళం నామీ సూర్యకవచం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి